कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोक सुब्रह्म विभ्रम चक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाङ्ग मङ्गलाभरणाङ्ग्रे मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् वेङ्कटेशाय मङ्गलम् आकालतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्तमृतरूपाय वेङ्कटेशाय मङ्गलम् विरक्ताय स्वामी पुष्करणे तटे रमया रममानाय वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठ विरक्ताय स्वामी पुष्करणे तटे रमया रममानाय वेङ्कटेशाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम् गोविन्द गोविन्द श्री संतान संपद वेंकटेश्वर स्वामी गोविन्द गोविन्द।